नमो नमः। प्रवेशपुस्तके विभक्तीनाम् अभ्यासः अस्ति। अत्र प्रथमपाठे प्रथमा विभक्तिः। प्रथमा विभक्तिः किमर्थम्? वाक्ये यः कर्ता अस्ति तस्य प्रथमा विभक्तिः भवति। एषा विभक्तिः कारकविभक्तिः अस्ति। कारकविभक्तिः इत्युक्ते किम्? यस्य शब्दस्य सम्बन्धः क्रियापदेन सह अस्ति सः कारकः। अधुना कारकशब्दस्य विशिष्टा विभक्तिः भवति। तेन किं भवति? तस्य शब्दस्य निश्चितरूपेण विशिष्टः अर्थः भवति। अत्र अस्ति प्रथमा विभक्तिः। यः क्रियां करोति सः कर्ता। प्रथमा विभक्तिः कर्तृपदं दर्शयति। एवं प्रथमा विभक्तिः कथमस्ति? अकारान्त पुल्लिङ्गशब्दाः, बालकः बालकौ बालकाः, एवं सर्वनामशब्दाः सः तौ ते, एकवचनं द्विवचनं बहुवचनम्। अनन्तरं स्त्रीलिङ्गशब्दाः। अत्र आकारान्त स्त्रीलिङ्गशब्दाः यथा महिला महिले महिलाः, बालिका बालिके बालिकाः एवम्। अनन्तरं सर्वनाम सा ते ताः, एषा एते एताः। दीर्घ ईकारान्त स्त्रीलिंग शब्दः गृहिणी गृहिण्यौ गृहिण्यः। एवं स्त्रीलिंग शब्दः। अनन्तरं नपुंसकलिंग शब्दः अकारान्त नपुंसकलिंगं फलं फले फलानि, यानं याने यानानि, वाहनं वाहने वाहनानि। सर्वनामपदानि तत् ते तानि। एते सर्वे अपि शब्दाः प्रथमपुरुषे सन्ति। वाक्ये एतेषाम् उल्लेखः अस्ति। यः वाक्यं वदति तस्य विषये नास्ति, यम् उद्दिश्य वाक्यं वदति तस्य विषये नास्ति, अन्यस्य विषये अस्ति। अतः एतस्य उल्लेखः प्रथमपुरुषः इति रूपेण भवति। यः वाक्यं वदति स्वस्य उल्लेखं करोति वाक्ये सः अस्ति उत्तमपुरुषः। अहम् आवां वयम् इति प्रथमा विभक्तिः अस्मत्सर्वनाम। यस्य विषये वदति, यम् उद्दिश्य वाक्यं वदति तस्य एव विषये वदति तर्हि युष्मत् सर्वनाम। मध्यम पुरुषः त्वं युवां यूयम्। एवं एते शब्दाः सन्ति प्रथमा विभक्ति मध्ये। अधुना एतेषाम् उपयोगं कृत्वा वाक्यरचना कथं भवति? अत्र कर्तृपदं प्रधानं, कर्ता महत्वपूर्णः। अतः अत्र अस्ति कर्तरि प्रयोगः, कर्तृवाच्य प्रयोगः। वर्तमानकालस्य व्याकरणे नाम अस्ति लट् इति। तर्हि वाक्यं भवति छात्रः पठति। अत्र छात्रः किं पठति? छात्रः पुस्तकं पठति। कर्तृपदस्य ईप्सितं पुस्तकम्, अतः पुस्तकम् इति वाक्ये कर्मपदम्। छात्रः पुस्तकं पठति इति कर्मयुक्तं वाक्यं सकर्मकं वाक्यम्। यत्र एवं क्रियायाः कृते कर्तृपदस्य ईप्सितं किमपि न भवति तत्र अकर्मकं क्रियापदम्। उदाहरणार्थं बालिका हसति,
महिला उपविशति, बालकः रोदिति। अत्र रोदिति, हसति, उपविशति, उत्तिष्ठति। अत्र कर्म नास्ति, अकर्मकं क्रियापदम्। अनन्तरम् अत्र द्वितीया विभक्तिः। अत्र कर्मपदं भवति, द्वितीया विभक्तिः कर्मपदस्य भवति। यथा अकारान्तशब्दः बालक इति शब्दस्य बालकं, बालकौ, बालकान्। मराठीमध्ये स लाते, स लानाते इति प्रत्ययाः सन्ति खलु। मुलाला इति। एवं त्याला, तं, तौ, तान्, त्यांना, तान्। एवं पुनः स्त्रीलिङ्गशब्दाः। बालिकां, बालिके, बालिकाः द्वितीया विभक्तिः। तां, ते, ताः, तिला, त्यांना। एवं मुलीला, बालिकां, महिलां, महिले, महिलाः। एवं नपुंसकलिङ्गशब्दाः। मित्रं, मित्रे, मित्राणि, मित्राला। एवं नपुंसकलिङ्गे द्वितीया विभक्तिः। अधुना एषापि कारकविभक्तिः अस्ति। कर्मपदस्य द्वितीया भवति। कर्तृवाच्ये कर्तरिप्रयोगे कर्मणः द्वितीया, कर्मपदस्य द्वितीया। उदाहरणार्थं बालिका लिखति। किं किं लिखति? लेखं लिखति, अक्षरमालां लिखति, गीतं लिखति, काव्यं लिखति, कवितां लिखति। एवं यत् लिखति तस्य कर्मपदस्य द्वितीया। अनन्तरम् उपपदविभक्तिः। उपपदम् इत्युक्ते किम्? विशिष्टं क्रियापदम् अस्ति चेत्, विशिष्टम् अव्ययम् अस्ति चेत् विभक्तीनाम् उपयोगः निश्चितः कृतः अस्ति। एतस्य अर्थः कः? कस्यचित् पदेन सम्बन्धः अस्ति, योगः अस्ति, तदा एषा विभक्तिः भवति। अतः एतस्याः नाम उपपदविभक्तिः इति। उदाहरणार्थं द्वितीया विभक्तिः कदा भवति? अधितिष्ठति, अधिवसति इति क्रियापदमस्ति। तदा कुत्र अधितिष्ठति, कुत्र अधिवसति, तस्य पदस्य द्वितीया विभक्तिः भवति। एवं व्याघ्रः वनम् अधिवसति, व्याघ्रः वनम् अधितिष्ठति। पुनः अभितः, परितः, उभयतः इति अव्ययानि सन्ति। कम् अभितः, तस्य पदस्य द्वितीया विभक्तिः भवति। गृहम् अभितः, पुष्पं परितः, मार्गम् उभयतः। अत्र द्वितीया विभक्तिः भवति। पुनः विना अव्ययम् अस्ति चेत् द्वितीया विभक्तिः। कं विना? उदाहरणार्थं जलं विना मीनः न जीवति। अत्र द्वितीया विभक्तिः भवति। एवं एतेषाम् उपयोगं कृत्वा वयं वाक्यानि लेखितुं शक्नुमः। अनन्तरं द्वितीया विभक्तिः अत्र रामरक्षास्तोत्रे एते श्लोकाः सन्ति यत्र द्वितीया विभक्तिः दृश्यते। तृतीया विभक्तिः। अधुना एतत् प्रथमं पूर्वम् अत्र कारकविभक्तिः। तृतीया विभक्तिः कदा भवति? यदा कर्मवाच्यम् अस्ति, कर्मणि प्रयोगे अत्र कर्तृपदस्य तृतीया विभक्तिः भवति। यथा बालकेन, बालकाभ्यां, बालकैः।
अकारान्त पुल्लिंग शब्दः। मुलाने इति नेयिषि निहि ईषि इति मराठी प्रत्ययाः सन्ति। एवं पुनः स्त्रीलिंगे बालिकया, बालिकाभ्यां, बालिकाभिः, मुलीने, मुलिनी एवं प्रत्ययाः मराठी भाषया सन्ति। अनन्तरं नपुंसकलिंगे तृतीयातः सप्तमी पर्यन्तं शब्दाः यथा पुल्लिङ्गशब्दाः च पुल्लिङ्गशब्दानां रूपाणि सन्ति तथा नपुंसकलिङ्गशब्दानां रूपाणि भवन्ति। अतः अत्रापि मित्रेण मित्राभ्यां, मित्रैः, बालकेन बालकाभ्यां, बालकैः एवम् अत्र समानं भवति, रूपं समानं भवति। अधुना एषा अस्ति कारकविभक्तिः। करणस्य साधनस्य तृतीया विभक्तिः भवति। तथा बालिका लिखति, बालिका किं लिखति? निबन्धं लिखति। तत्र कर्म अस्ति निबन्धः, तस्य द्वितीया भवति, निबन्धं लिखति। किन्तु केन साधनेन लिखति? लेखनी अस्ति, तर्हि बालिका लेखन्या लिखति। सुधाखण्डः अस्ति, बालिका सुधाखण्डेन लिखति। एवं तत्र साधनम् अस्ति, साधनस्य तृतीया भवति। भाषा अस्ति, वयं वदामः, केन साधनेन वदामः? वयं भाषया वदामः। छात्राः संस्कृतेन काव्यं पठन्ति, संस्कृतेन काव्यं वदन्ति, वाक्यं वदन्ति। पुनः नायकः देहलीं गच्छति, दिल्ली नगरं गच्छति, कथं? साधनं विमानं, विमानेन दिल्ली नगरं गच्छति। एवं साधनस्य तृतीया। इदानीम् उपपदविभक्तिः अस्ति तृतीया। सः इति अव्ययम् अस्ति, सः केन सह? तस्य तृतीया विभक्तिः भवति। अत्र अस्ति सः, साकं, सार्धम्, अर्थः समानः। मित्रेण सह, मित्रेण साकं, मित्रेण सार्धं, समानः अर्थः। विना इति अव्ययमस्ति चेत् पुनः तृतीया विभक्तिः भवति। जलेन विना मीनः न जीवति। एवं वयं वाक्यानि लेखितुं शक्नुमः। चतुर्थी विभक्तिः बालकाय, बालकाभ्यां, बालकेभ्यः पुल्लिङ्गे मुलाला। पुनः मराठी मध्ये साठी इति, मुलासाठी। एवं बालकाय इति चतुर्थी विभक्तिः। स्त्रीलिङ्गे बालिकायै, बालिकाभ्यां, बालिकाभ्यः, मुलीसाठी, मुलीला। नपुंसकलिङ्गे मित्राय, मित्राभ्यां, मित्रेभ्यः। इदानीम् एषा कारकविभक्तिः अस्ति। कोणासाठी? साठी इति। संप्रदानं कस्य कृते? ज्याच्यासाठी, यस्य कृते, तस्य चतुर्थी विभक्ति भवति। बालिका अभ्यासाय निबन्धं लिखति, बालिका सफलतायै परिश्रमं करोति। एवं माता बालकाय भोजनं यच्छति, ददाति, माता देवाय पुष्पं समर्पयति। एवं संप्रदानम्। पुनः उपपद विभक्तिः अस्ति, चतुर्थी विभक्ति। कुप्यति, क्रुध्यति, द्रुह्यति इति क्रियापदमस्ति, असूयति, तर्हि चतुर्थी विभक्तिः भवति। दुर्जनः सज्जनेभ्यः असूयति, कुप्यति, क्रुध्यति, द्रुह्यति। पुनः रोचते इति क्रियापदमस्ति। रोचते इत्युक्ते प्रियम् अस्ति। गणेशाय
मोदकाः रोचन्ते। पुनः नमः इति अव्ययमस्ति। नमः शिवाय, श्रीगणेशाय नमः। एवं चतुर्थी विभक्ति भवति। शिवायै नमः। एवं नमस्तस्यै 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 नमो नमः। अत्र नमः अव्ययस्य योगे चतुर्थी विभक्तिः भवति। पुनः स्वस्ति इति कल्याणं क्रियापदमस्ति। क्षम्यताम्, अव्ययम् अस्ति। स्वस्ति इति अव्ययम् अस्ति। जनेभ्यः स्वस्ति एव कल्याणम् अस्तु इति। एवं वाक्यानि लिखामः। पञ्चमी विभक्तिः बालकात्, बालकाभ्यां, बालकेभ्यः इति अकारान्तपुल्लिङ्गशब्दः। बालिकायाः, बालिकाभ्यां, बालिकाभ्यः स्त्रीलिङ्गशब्दः। पासून्, ऊन् हून् एवं प्रत्ययाः मराठी भाषया सन्ति। मित्रात्, मित्राभ्यां, मित्रेभ्यः एवं पञ्चमी विभक्तिः अस्ति। अपादानं यस्मात् दूरं गच्छति, यस्मात् निर्गच्छति तस्य पञ्चमी विभक्तिः भवति। बालिका मुम्बई नगरात् आगच्छति। फलानि वृक्षेभ्यः पतन्ति। कुतः दूरं गच्छन्ति तस्य पञ्चमी विभक्तिः भवति। अत्र उपपदविभक्तिः पञ्चमी। यस्मात् भयं तस्य पञ्चमी भवति। यथा त्रस्यति, बिभेति इति क्रियापदमस्ति। पुनः कस्मात् विरमति एवं क्रियापदम् अस्ति, तत्र पञ्चमी विभक्तिः भवति। अनन्तरं पूर्वं, पूर्वः, परः इति विशेषणम् अस्ति। तरभाववाचकविशेषणम् अस्ति। अन्यथा बहिः इति अव्ययम् अस्ति, तर्हि पञ्चमी विभक्तिः भवति। ग्रामात् बहिः वनम् अस्ति। पुनः तरभाववाचकः हिमालयः, विन्ध्यपर्वतात् उन्नततरः एवं। पूर्वः, परः, सोमवासरः, मङ्गलवासरात् पूर्वः एवम्। अत्र पञ्चमी विभक्तिः भवति। एवं वयं वाक्यानि रचयामः। पञ्चमी विभक्तिः अस्ति, तत्र तः प्रत्ययः अपि भवितुम् अर्हति। यतः अहं चिपूर्णात् मुम्बईं गच्छामि, अहं चिपूर्णतः मुम्बईं गच्छामि एवं तः प्रत्ययस्य योजना भवति। पुनः षष्ठी विभक्तिः साची, से चाची एवं प्रत्ययाः मराठी भाषया सम्बन्धवाचक षष्ठी। बालकस्य, बालकयोः, बालकानां पुल्लिङ्गे, बालिकायाः, बालिकयोः, बालिकानां स्त्रीलिङ्गे, मित्रस्य, मित्रयोः, मित्राणां नपुंसकलिङ्गे एवं प्रत्ययाः भवन्ति। एषा कारकविभक्तिः नास्ति, एषा सम्बन्धवाचक विभक्तिः अस्ति, षष्ठी विभक्तिः। एतस्याः उपयोगः बहुत्र भवति। पुनः यत्र तुमुन् प्रत्ययः अस्ति तस्य स्थाने चतुर्थी विभक्तिः भवति। उदाहरणार्थम् अहं पठितुं ग्रन्थालयं गच्छामि। इदानीं पठितुं तुमुन् प्रत्ययः अस्ति, तस्य स्थाने अहं पठनाय ग्रन्थालयं गच्छामि। पठनाय इति चतुर्थी विभक्तिः भवति। पुनः यत्र क्रियापदस्य विभाजनम् अस्ति तत्रापि षष्ठी विभक्तिः भवति। उदाहरणार्थम् अहं धनं ददामि, अहं धनस्य दानं करोमि।
अहं पुस्तकं पठामि, अहं पुस्तकस्य पठनं करोमि। एवं षष्ठी विभक्तिः भवति। षष्ठी विभक्तिः सम्बन्धं दर्शयति, स्वामित्वं दर्शयति, आप्तत्वं दर्शयति, अवयवत्वं दर्शयति। षष्ठी विभक्तिः सम्बन्धवाचक विभक्तिः अस्ति, कारक विभक्तिः नास्ति। उपपद विभक्तिः अस्ति षष्ठी, कुत्र भवति? यथा तमभाववाचकः सर्वेषु सर्वेषां पर्वतानां हिमालयः उन्नततमः। एवं तमभाववाचके पुनः अनन्तरम् इति अव्ययमस्ति, अपेक्षया इति शब्दः अस्ति, तत्रापि षष्ठी विभक्तिः भवति। स्वागतगीतस्य अनन्तरम् अतिथिपरिचयः। सौरभस्य अपेक्षया सचिनः सम्यक् क्रीडति। एवं षष्ठी विभक्तिः भवति। अनन्तरं सप्तमी विभक्तिः। बालके बालकयोः बालकेषु सप्तमी। अनन्तरं बालिकायां बालिकयोः बालिकासु सप्तमी स्त्रीलिङ्गे। नपुंसकलिङ्गे मित्रे मित्रयोः मित्रेषु सप्तमी। अधिकरणस्य कारकविभक्तिः अस्ति, अधिकरणस्य सप्तमी, आधारस्य सप्तमी। कालदर्शकः शब्दः, स्थलदर्शकः शब्दः, विषयदर्शकः शब्दः सप्तमी विभक्ति मध्ये भवति। अहं चिपूणे निवसामि, बालिका मुम्बईनगरे निवसति। एवं सप्तमी विभक्तिः भवति। उपपद विभक्तिः अस्ति, वितरति, वितरणं करोति, तत्र वितरति। धनिकः दरिद्रेषु धनं वितरति। पुनः तमभाववाचकम् अस्ति, सर्वेषु पर्वतेषु